पृथिव्यापस्तेजो वायुराकाशामे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा शब्दस्पर्शरूपरसगन्धा मे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा मनोवाक्काय कर्माणि मे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा अव्यक्तभावेरहङ्कारेर्ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा आत्मा मे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा अन्तरात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा परमात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजामि पाप्मा भूयासर्गस्वाहा क्षुधे स्वाहा क्षुत्पिपासाय स्वाहा विविट्यै स्वाहा अर्ग्विधानाय स्वाहा कषोत्काय स्वाहा क्षुत्पिपासामलम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहो अभूतिमसमृद्धिम् च सर्वाण्यर्णलमे पाप्मानग् स्वाहा अथवा योरेकादश पुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागोरुद्राणागुस्थाने स्मरेजसा भानि व्यपदातानागोरुद्राणागुस्थाने स्मरेजसा भानि वासिकवैद्युदानागोरुद्राणागुस्थाने स्मरेजसा भानि रजदानागोरुद्राणागुस्थाने स्मरेजसा भानि परुषाणागोरुद्राणागुस्थाने स्मरेजसा भानि श्यामानागोरुद्राणागुस्थाने स्मरेजसा भानि कपिलानागोरुद्राणागुस्थाने स्मरेजसा भानि अतिलोहितानागोरुद्राणागुस्थाने स्मरेजसा भानि ऊर्ध्वानागोरुद्राणागुस्थाने स्मरेजसा भानि अवपतन्तानागोरुद्राणागुस्थाने स्मरेजसा भानि वैद्युतानागोरुद्राणागुस्थाने स्मरेजसा भानि प्रभ्राजमानीनागोरुद्राणीनागुस्थाने स्मरेजसा भानि व्यासकवैद्युतानागोरुद्राणीनागुस्थाने स्मरेजसा भानि रजतानागोरुद्राणीनागुस्थाने स्मरेजसा भानि वरुषाणागोरुद्राणीनागुस्थाने स्मरेजसा भानि श्यामानागोरुद्राणीनागुस्थाने स्मरेजसा भानि कपिलानागोरुद्राणीनागुस्थाने स्मरेजसा भानि अतिलोहितीनागोरुद्राणीनागुस्थाने स्मरेजसा भानि ऊर्ध्वानागोरुद्राणीनागुस्थाने स्मरेजसा भानि अतिलोहितीनागोरुद्राणीनागुस्थाने स्मरेजसा भानि अवपतन्तीनागोरुद्राणीनागुस्थाने स्मरेजसा भानि वैद्युतीनागोरुद्राणीनागुस्थाने स्मरेजसा भानि ओम भूर्भुवस्वः ऋष्मयो रूपाणि वोमिथन्मानोमिथनगोरेध्वम् वेदोक्तदिव्यसुवर्णमन्त्रपुष्पम् समर्पयामि नीराजनम् ॐ वेदाहमेदम् पुरुषम् महान्तम् आलित्यवर्णम् तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदमुजदास्ते यश्वजप्रयदा भूता जुहुयादाद्यमन्वहम् श्रियः पञ्चलयच्चञ्च श्रीकामस्तदञ्जपेल सम्राजम् च विराजम् चाभिश्रीर्याचनो गृहे लक्ष्मीरास्तस्ययामुखे तयामासगोसृजामती सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु नक्षत्रपूर्वक आदित्यादिनवग्रह देवताभ्यो नमः आनन्दकर्पूरनीराजनम् दर्शयामि नीराजनानन्तरम् शुद्धाचमनीयम् समर्पयामि हर नमः पार्वतीपतये हर हर महादेव हर गोविन्द गोविन्द यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे पापोऽहम् पापकर्माहम् पापात्मा पापसम्भवः त्राहि माम् कृपया देव शरणागतवत्सला अन्यथा शरणम् नास्ति त्वमेव शरणम् मम
तस्मात्कारुण्यभावेन रक्ष रक्ष महेश्वरा मण्डपस्थित आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः आत्मप्रदक्षिण नमस्कारार्थं पुष्पाणि समर्पयामि ॐ बुद्ध्यस्वाग्ने प्रतिजागृह्येन विश्वाभूर्ते सगोसुजेधामयम् च पुनः कृण्वग्रस्तापितरं युवानमन्वादागोसेत्वयितन्तु आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः प्रार्थना नमस्कारान् समर्पयामि छत्रमाच्छादयामि चामरं बीजयामि स्वमवा एकस्य राज्यमादत्ते यो राजासन् राज्यो वा सोमेन यजते देवसुवामेतानि हवीगोषि भवन्ति एतावन्तो वै देवानागोसवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुवन्दे राज्याय देवसो राजा भवति हिरण्यपात्रं मधव पूर्णं ददाति मधव्योसानीति एकधा ब्रह्मण उपहरति एतथैव यजमान आयुस्तेजो दधाति चामरं बीजयामि नृत्यं दर्शयामि गीतं श्रावयामि अश्वानारोहयामि गजानारोहयामि समस्तराजोपचार भक्त्युपचार शक्त्युपचार मन्त्रोपचार पूजां समर्पयामि शिवश्चर्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति अपराध नमस्कारान् समर्पयामि आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः नक्षत्रपूर्वक आदित्यादिनवग्रह देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु एतत्फलं श्रीपरमेश्वरार्पणमस्तु यजमानस्य तत्तद्गोत्राणां नामधेयानां यजमानस्य सर्वारिष्टपरिहारोऽस्तु सकलमनोरथाः परिपूर्णा भवन्तु ॐ उत्बुद्ध्यस्व बुद्ध्यस्वोरुद्बुद्ध्यस्वाग्ने अग्ने बुद्ध्यस्वोरुद्बुद्ध्यस्वाग्ने बुद्ध्यस्वाग्ने अग्ने बुद्ध्यस्व बुद्ध्यस्वाग्ने प्रत्यग्ने बुद्ध्यस्व बुद्ध्यस्वाग्ने प्रति अग्ने प्रत्यग्ने अग्ने प्रतिजागृहि जागृहि प्रत्यग्ने अग्ने प्रतिजागृहि प्रतिजागृहि जागृहि प्रतिजागृह्येन मेनं जागृहि प्रतिजागृह्येन जागृह्येन मेनं जागृहि जागृह्येन इष्टापूर्ते इष्टापूर्ते जागृहि जागृह्येन इष्टापूर्ते एनमिष्टापूर्ते इष्टापूर्ते एनमेनमिष्टापूर्ते सगोसमिष्टापूर्ते एनमेनमिष्टापूर्ते सौ इष्टापूर्ते सगोसमिष्टापूर्ते इष्टापूर्ते सगोसुजेथा गोसुजेथा गोसमिष्टापूर्ते इष्टापूर्ते सगोसुजेथा इष्टापूर्ते इति इष्टापूर्ते सगोसुजेथा गोसुजेथा गोसगोसगोसुजेथा भय भय गोसुजेथा गोसगोसगोसुजेथा भयो सुजेथा भय भय गोसुजेथा गोसुजेथा भयं च चाय गोसुजेथा गोसुजेथा भयं च अजं च चायमजं च चेति च पुनः कण्वन् कण्वन् पुनः पुनः कण्वग्गस्तात् कण्वन् पुनः पुनः कण्वग्गस्ता कण्वग्गस्तात् कण्वन् कण्वग्गस्ता पितरं पितरन्ता कण्वन् कण्वग्गस्ता पितरम् तापितरं पितरन्तात्ता पितरं युवानं युवानं पितरन्तात्ता पितरं युवानो पितरं युवानं युवानं पितरं पितरं युवानमन्वादागोसेत् अन्वादागोसेत् युवानं पितरं पितरं युवानमन्वादागोसेत् युवानमन्वादागोसेत् अन्वादागोसेत् युवानं युवा मन्वादागोसेत् त्वयि त्वय्यन्वादागोसेत् युवानं युवानमन्वादागोसेत् त्वयि
अन्वादागोषेत्तयितन्तो अन्वादागोषेदित्यनो आदागोषेत् तयितन्तन्तन्तयित्तयितन्तो मेतमेतन्तन्तयित्तयितन्तो मेतो तन्तुमेतमेतन्तन्तन्तन्तुमेतम् एतमित्येतौ शतमानम् भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति अधिदेवता प्रत्यधिदेवता सहित बुधग्रह ప్రసాద సిద్ధిరస్తు. ఈనాటి వారాధిపతి అయినటువంటి బుధుడి యొక్క అనుగ్రహాన్ని మనమంతా కూడా పొందాలనేటువంటి ఒక సరైనటువంటి స్థితిని మనమంతా కల్పించుకోవాలని ఆ దేవతలను ప్రార్థిస్తూ బుధగ్రహ మూలమంత్రాన్ని ఘనంలో ఆశీర్వచనంగా వినిపించారు నా కృత్తిక స్వాములు. ఈనాటి కార్యక్రమం ఇంతటితో ముగిస్తున్నాను. తిరిగి రేపటి కార్యక్రమంలో కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.